श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ साक्षान्मूलप्रमाणाय विष्णोरमिततेजसे आद्याय सर्ववेदानां ऋग्वेदाय नमो नमः। ॐ जातवेदसे सुनवामसो ममराति यतो निदहात वेदः स नः पर्षदति दुर्गानि विश्वानावेव सिन्धुं दुरितात्यग्निः तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः। अग्ने त्वं वारयानव्यो अस्मान् स्वस्तिभिरति दुर्गानि विश्वा पुश्च पृथ्वी बहुलान उर्वे भवातो गायतनयाय संयोः विश्वानिनो दुर्गः जातवेदः सिन्धुन्ननावादुरिता च पर्षि अग्ने अत्रिवन्मनसा गृणानो अस्माकं बोध्यविता तनूनां प्रतनाजुतगुं सहमानमुग्रमग्निगुं हुवेम परमाच्चधस्थात् स नः पर्षदति दुर्गानि विश्वाक्षामद्देवो अतिदुरितात्यग्निः प्रत्नोषिकमेड्यो अध्वरेषु सनाच्च होतानव्यश्च तत्सि स्वाञ्चाग्ने तनुपं पिप्रयस्वास्मभ्यं च सौभगमागतस्व गोभिर्जुष्टमयुतो निषक्तं तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमपि संवसानो वैष्णवीन् लोक इह मादयन्तां कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गः प्रचोदयात्। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।